ॐ यो पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा अपवा पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति ययेवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायुरायतनं वेद आयतनवान् भवति आपो वै वायुरायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति असो वै दपन्नवामायतनम् आयतनवान् भवति यो मुष्यदपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यदपद आयतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति चन्द्रमा अपवायतनम् आयतनवान् भवति यः चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपवामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति वर्जन्यो वा अपवामायतनम् आयतनवान् भवति यवर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै वर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति संवत्सरो वा अपवामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठतां वेद प्रध्येव तिष्ठति राजाधिराजाय प्रशक्य सायिने नमो वयं वैश्रवणाय गुर्मगे समेकामाकामकामाय मह्यम् कामेश्वरो वैश्रवणो ददात् कुबेराय वैष्णवराय महाराजाय नमः।